शिशुसंस्कृतं मनःकामना भगवन् त्वदीयभक्तिं न कदापि विस्मरेयं निजदेशजातिसेवासक्तो हरेभवेयं भगवन् भक्तिं न कदापि विस्मरेयम् निज देस जाती सेवा सक्तो हरि भवेयम् जायत जातुनोमि परपीडना भेलाशः दीने सहाय हीने सततं प्रबो द्रवेयं भगवन् त्वदीयभक्तिं न कदापि विस्मरेयं गतिरस्तु सर्वदेशे रतिरस्तु नैजवेषे गुरुपादयोर्निर्देशे समनः प्रवर्तयेयं भगवन्त्वदीयभक्तिं न कदापि विस्मरेयम् न विभो परापवादे समुदेतु मेनुरागः परकीयवित् भागं मनसापि नो हरेयं भगवन् त्वदीयभक्तिं न कदापि विस्मरेयं कुरुते सदा विनीतो विनयं कृपैकसिन्धो गुरुपु जवृन्दसेवा करणे वयोनयेयं भगवन्त्वदीयभक्तिं न कदापि विस्मरेयं निजदेशजातिसेवासक्तो हरे भवेयम् हरे भवेयम्